ईशावास्योपनिषत्। ॐ पूर्णमदः ॐ पूर्णमदः ॐ पूर्णमदः पूर्णमिदं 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 पूर्णात् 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 पूर्णमुदच्यते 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 पूर्णस्य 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 पूर्णमादाय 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 पूर्णमेवाव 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 शिष्यते शिष्यते शिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। ॐ ईशावास्यम् ॐ ईशावास्यम् ॐ ईशावास्यम् इदग्गुं सर्वम् इदग्गुं सर्वम् इदग्गुं सर्वम् यत्किञ्च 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 जगत्यां जगत् जगत्यां जगत् जगत्यां जगत् तेन त्यक्तेन तेन त्यक्तेन तेन त्यक्तेन भुञ्जीथा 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 मा गृध मा गृध मा गृध कस्य स्विद्धनम् कस्य स्विद्धनम् कस्य स्विद्धनम् कुर्वन्नेवेह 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 कर्माणि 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 जिजीविषे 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 क्षतग्गुं समाः क्षतग्गुं समाः क्षतग्गुं समाः। एवं त्वयि एवं त्वयि एवं त्वयि नान्यथे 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 तोऽस्ति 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 न कर्म न कर्म न कर्म लिप्यते नरे लिप्यते नरे लिप्यते नरे आसूर्यानाम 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 ते लोका ते लोका ते लोका अन्धेन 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 तमसावृताः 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 तागुंस्ते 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 प्रेत्याभिगच्छन्ति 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 एके चात्
एके चात् महनो जनाः महनो जनाः महनो जनाः अनेजदेकम् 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 मनसो जवीयो मनसो जवीयो मनसो जवीयो नैनद्देवा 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 आप्नुवन् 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 पूर्वमर्षत् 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 तद्धावतो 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 ज्ञानत्येति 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 तिष्ठत्तस्मिन् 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 नपोमा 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 तरिष्वा दधाति तरिष्वा दधाति तरिष्वा दधाति तदेजति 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 तन्नेजति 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 तद्धूरे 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 तद्वन्तिके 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 तदन्तरस्य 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 सर्वस्य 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 तदु सर्वस्यास्य तदु सर्वस्यास्य तदु सर्वस्यास्य बाह्यतः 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 यस्तु सर्वाणि यस्तु सर्वाणि यस्तु सर्वाणि भूतान्यात्मन्ये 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 वानुपश्यति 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 सर्वभूतेषु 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 चात्मानं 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 ततो न ततो न ततो न विजुगुप्सते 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 यस्मिन् सर्वाणि यस्मिन् सर्वाणि यस्मिन् सर्वाणि भूतान्यात् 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 मयिवाभू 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 द्विजानतः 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 तत्र को तत्र को तत्र को मोहक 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 एकत्वम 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 नुपश्यतः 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 सपर्यगा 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 क्षुक्रम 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 कायम
कायम कायम व्रणम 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 स्नाविरगुं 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 शुद्धमपापविद्धं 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 कविर्मणीषी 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 परिभूस्वयम्भू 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 या आर्था या आर्था या आर्था तथ्यतोऽर्थाने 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 व्यदधा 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 शाश्वतीभ्यः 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 समाभ्यः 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 अन्धं तम अन्धं तम अन्धं तम प्रविशन्ति ये प्रविशन्ति ये प्रविशन्ति ये अविद्यामुपासते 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 ततो भूय इव ततो भूय इव ततो भूय इव ते तमो ते तमो ते तमो यवुविद्याया गुम्रताः यवुविद्याया गुम्रताः यवुविद्याया गुम्रताः अन्यदेवाहो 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 विद्यया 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 अन्यदा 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 हुरविद्यया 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 इति शुश्रुम इति शुश्रुम इति शुश्रुम धीराणां ये धीराणां ये धीराणां ये नस्तद्विजचक्षिरे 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 विद्यां च विद्यां च विद्यां च विद्यां च विद्यां च विद्यां च यस्तद्वेदो भयगुंसः यस्तद्वेदो भयगुंसः यस्तद्वेदो भयगुंसः अविद्यया मृत्युं तीर्त्वा अविद्यया मृत्युं तीर्त्वा अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते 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 अन्धं तमः प्रविशन्ति ये अन्धं तमः प्रविशन्ति ये अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते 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 ततो भूय इव ते तमो ततो भूय इव ते तमो ततो भूय इव ते तमो यवुसम्भूत्यागुम्रताः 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 अन्यदेवाहो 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 सम्भवात् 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 अन्यदा आहुर अन्यदा आहुर अन्यदा आहुर सम्भवात् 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 इति शुश्रुम इति शुश्रुम
इति शुश्रुम धीराणां ये नस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं तत्त्वं पूषन्नपावृणु सत्यधर्माय धृष्टये पूषन्नेकर्षेयमः सूर्य प्राजापत्यव्यूहरश्मीन् समूहतेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ पुरुष सोऽहमस्मि वायुरनिल ममृतमथेदं भस्मान्तगुशरीरम् ॐ क्रतुं स्मर कृतगुं स्मर क्रतुं स्मर कृतगुं स्मर अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जो हुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम
नम उक्तिं विधेम। ॐ पूर्णमदः ॐ पूर्णमदः ॐ पूर्णमदः पूर्णमिदं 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 पूर्णात् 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 पूर्णमुदच्यते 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 पूर्णस्य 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 पूर्णमादाय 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 पूर्णमेवाव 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 शिष्यते शिष्यते शिष्यते। ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः।